संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हमने ईकारांत स्त्रीलिंग शब्दों के और अकारांत नपुंसक लिंग शब्दों के बहुवचन रूपों का अभ्यास किया। इस पाठ में अन्य विध शब्दों के भी द्वितीय विभक्ति रूपों की जानकारी प्राप्त करेंगे। नमो नमः। संस्कृतभाषाशिक्षणे भवतां सर्वेषां स्वागतम्। पूर्वतनपाठेषु वयं विभक्तीनां विषये अभ्यासं कृतवन्तः। विशेषतया द्वितीयाविभक्तिविषये अभ्यासं कुर्वन्तः आस्म। अकारान्त पुल्लिङ्गशब्दानाम्, अकारान्त नपुंसकलिङ्गशब्दानाम्, आकारान्त ईकारान्त स्त्रीलिङ्गशब्दानां च द्वितीयाविभक्तिरूपाणि वयं ज्ञातवन्तः। इदानीं ततः अग्रिमम् अभ्यासं वयं कुर्मः। कविः कपिः गिरिः मणिः एते सर्वे इकारान्तपुल्लिङ्गशब्दाः। इकारान्तपुल्लिङ्गशब्दाः एतेषां बहुवचनरूपम् एवं भवति: कविः कवीन्। कपिः किं भवति? कपीन्। गिरिः गिरीन्। मणिः एवम् इकारान्तशब्दानां बहुवचनरूपाणि भवन्ति। कविः कवीन्। वदन्तु, कविः कपिः गिरिः मणिः। अहं मम गृहं प्रति कवीन् आह्वयामि। अहं कपीन् ताडयामि। अहं गिरीन् आरोहामि। अहं मणीन् आनयामि। एवं रूपेण एतेषां वाक्ये प्रयोगः भवति। इदानीम् एकस्य कोष्टकस्य साहाय्येन एतद्विषये अधिकम् अभ्यासं कुर्मः। सः मुनयः नमति। भवद्भिः मुनयः इत्यस्य द्वितीयाविभक्तिरूपं मुनीन् इति वक्तव्यं। तथा योजयित्वा पूर्णं वाक्यं वक्तव्यं। यथा सः मुनयः नमति। सः कपयः ताडयति। सः अरयः मारयति। अरिः शत्रुः इत्यर्थः। सः मणयः आनयति। अहं सः न वदामि, भवन्तः वदन्तु। सन्धयः पठति। ऋषयः पश्यति। व्याधयः निवारयति। इदानीम् एतेषु यस्य कस्यापि शब्दस्य उपयोगं कृत्वा भवन्तः वाक्यानि वदन्तु। भवती आरम्भं करोतु। अहं कपीन् दृष्ट्वा सन्तोषम् अनुभवामि। कपीन् दृष्ट्वा सन्तोषम् अनुभवति, बहु समीचीनं। भवती वदतु। यजमानः अतिथीन् स्वागतीकरोति। समीचीनं। भवती वदतु। अहं हिमालये ऋषीन् दृष्टवती। समीचीनं। मुनीन् दृष्ट्वा प्रेरणां प्राप्नोमि। वयं सर्वान् सन्धीन् पठामः। अब आप जान गए होंगे कि इकारांत पुल्लिंग शब्दों का द्वितीय विभक्ति बहुवचन रूप कवीन, कपीन, हरीन ऐसे होते हैं। एवमेव गुरुः पठन्तु। साधुः। जन्तुः। प्रभुः। एते सर्वे उकारान्त पुल्लिङ्गशब्दाः। एते सर्वे उकारान्त पुल्लिङ्गशब्दाः। द्वितीयाविभक्तौ एतेषां रूपाणि गुरुं, साधुं, जन्तुं, प्रभुम् इति एकवचने भवन्ति। बहुवचनरूपाणि तु गुरुं, गुरून्। वदन्तु। साधुं, साधून्। वदन्तु। जन्तुं, जन्तून्। वदन्तु। प्रभुम् एकवचने, बहुवचने प्रभून्। वदन्तु। एवं बहुवचनरूपाणि भवन्ति। गुरून्, साधून्, जन्तून्, प्रभून् इत्यादीनि रूपाणि भवन्ति। इदानीं प्रथमम् एतेषां रूपाणाम् अभ्यासं कुर्मः। अत्र उकारान्ताः केचन शब्दाः सन्ति। एतेषाम् एकवचनरूपं बहुवचनरूपं च भवन्तः वदन्तु। यथा गुरुः, गुरुं, गुरून्। वदन्तु। गुरुः, जन्तुः, बन्धुः, पटुः, अणुः, साधुः, पशुः, बिन्दुः, धातुः। उकारान्त पुल्लिङ्गशब्दानाम् एकवचनरूपं बहुवचनरूपं च ज्ञातवन्तः। इदानीम् एतेषाम् उपयोगं कृत्वा वाक्यानि वदन्तु। भवती आरम्भं करोतु। अहं साधून् नमस्करोमि। समीचीनम्। अहं पशून् पालयामि। समीचीनम्। पटून् बालान् सर्वे इच्छन्ति। उत्तमम्। सेवकः प्रभून् नमस्करोति। माता शिशून् पालयति। समीचीनम्। जले जन्तून् पश्यामि। अहं बन्धून् आह्वयामि। अहं धातून् पठामि। अनूपः मठं गत्वा गुरून् नमस्करोति। उकारांत पुल्लिंग शब्दों का द्वितीय विभक्ति बहुवचन रूप साधून, गुरून, विष्णून ऐसे होते हैं। अग्रे नीतिः, स्मृतिः, रीतिः, धूलिः इत्यादयः एते सर्वे इकारान्त स्त्रीलिङ्गशब्दाः। एतेषां द्वितीयाविभक्तिरूपे नीतिं, नीतीः, स्मृतिं, स्मृतीः इति भवति एकवचनं बहुवचनं च। इदानीं बहुवचनरूपाणि भवन्तः वदन्तु। नीतिः, नीतीः, स्मृतिः, रीतिः, धूलिः, जातिः, तिथिः, भित्तिः। रात्रिः, कृतिः, युवतिः, मतिः। एतेषां वाक्ये प्रयोगः एवं भवति। यथा भित्तिः, भित्तिं, भित्तीः। सेविका भित्तिं मार्जयति। सेविका भित्तीः मार्जयति। रात्रिः, रात्रिं, रात्रीः। अहं रात्रिं यापयामि। अहं रात्रीः यापयामि। युवतिं, युवतीः। युवतिमण्डले युवतिं सम्मानयन्ति। युवतीः सम्मानयन्ति। भवन्तः जानन्ति एव यत् पितृ शब्दः ऋकारान्तः शब्दः। एवमेव भ्रातृ, कर्तृ, कार्यकर्ता इत्यादि वदामः। कर्तृ शब्दः, एते सर्वे ऋकारान्ताः शब्दाः, ऋकारान्त पुल्लिङ्गशब्दाः। एवमेव मातृ, स्वसृ इत्यादयः ऋकारान्त स्त्रीलिङ्गशब्दाः। एतेषामपि द्वितीयाविभक्तौ एकवचनरूपं बहुवचनरूपं च जानीमः इदानीं। पिता, पितरम्। द्वितीयाविभक्ति एकवचने पितरम्, बहुवचने पितॄन्। पितरं, पितॄन्। एवमेव भ्राता एकवचने भ्रातरं, बहुवचने किम्? यथा पितॄन् अस्ति तथा भ्रातॄन्। कर्तृ, कर्ता, तस्य एकवचने कर्तारं, बहुवचने कर्तॄन्। वदन्तु बहुवचने किं रूपम्? कार्यकर्तारं, कार्यकर्तॄन्। वदन्तु। माता, मातरम्। अहमेव वदामि, एकवचने मातरं, बहुवचने मातृः। मातृः। स्वसा, स्वसारं, स्वसृः। स्वसारं, स्वसृः। स्वसा इत्युक्ते भगिनी इत्यर्थः। एते सर्वेपि ऋकारान्त शब्दाः। एतेषां वाक्ये प्रयोगः एवं भवति। यथा वयं कार्यकर्तॄन् सम्मानयामः, भगिन्यः भ्रातॄन् इच्छन्ति, सर्वे अस्माकं मातॄः पूजयामः। एतादृश वाक्यानि वयं वदामः। अधिवक्तॄन् वयं पश्यामः, अभियन्तॄन् दृष्ट्वा तैः सह सम्भाषणं कुर्मः। एतादृशानि वाक्यानि भवन्ति। ऋकारांत पुल्लिंग शब्दों का द्वितीय विभक्ति बहुवचन रूप पुत्रीन, भ्रातृन, कार्यकर्तृन इस प्रकार होते हैं। और स्त्रीलिंग शब्दों का तो मातृः, स्वसृः इस प्रकार हैं। अहम् इदानीं भगवद्गीतायाः प्रथमाध्यायस्य एकं श्लोकं श्रावयामि। तत्र द्वितीया विभक्ति बहुवचन रूपाणि बहूनि प्रयुक्तानि सन्ति, सावधानेन शृण्वन्तु। तत्र पश्यस्मितान् पार्थः पितॄन् पितामहान् आचार्यान्। मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि। अत्र पश्यन्तु कति द्वितीयाविभक्तिरूपाणि सन्ति इति। तत्र अपश्यत् पार्थः, कान् अपश्यत्? स्थितान्, पितॄन्, पितामहान्, आचार्यान्, मातुलान्, भ्रातॄन्। भवन्तः वदन्तु अग्रे किमस्ति? सखीन्, श्वशुरान्, सुहृदः चैव। सुहृदः इत्यपि द्वितीयाविभक्ति बहुवचनं, तस्य पाठनं नाभवत्। एतानि सर्वाणि द्वितीयाविभक्ति बहुवचनरूपाणि। इदानीमस्ति सुभाषितश्रवणस्य समयः। आगच्छन्तु एकं सुभाषितं शृणुमः। निन्दन्तु नीति निपुणाः यदि वा स्तुवन्तु, निन्दन्तु नीति निपुणाः यदि वा स्तुवन्तु, लक्ष्मीः समाविशतु गच्छतु वा यथेष्टम्। अद्यैव वा मरणमस्तु युगान्तरे वा, अद्यैव वा मरणमस्तु युगान्तरे वा, न्यायात् पथः प्रविचलन्ति पदं न धीराः, न्यायात् पथः प्रविचलन्ति पदं न धीराः। निन्दन्तु नीति निपुणाः यदि वा स्तुवन्तु, लक्ष्मीः समाविशतु गच्छतु वा यथेष्टम्। अद्यैव वा मरणमस्तु युगान्तरे वा, न्यायात् पथः प्रविचलन्ति पदं न धीराः, न्यायात् पथः प्रविचलन्ति पदं न धीराः, पदं न धीराः, पदं न धीराः। अस्मिन् सुभाषिते सुभाषितकारः धीराणां व्यवहारं वर्णितवान् अस्ति। धीराः सर्वदापि न्याय्येन मार्गेण एव चलन्ति। तेषां व्यवहारं दृष्ट्वा केचन निन्दन्तु अथवा अन्ये केचन श्लाघनं वा कुर्वन्तु, तथापि ते विचलिताः न भवन्ति। तेषां तादृशव्यवहारेण यथेष्टं धनसम्पादनं भवतु अथवा विद्यमानं धनम् अपि नष्टं भवतु नाम, तथापि ते विचलिताः न भवन्ति। तादृशव्यवहारेण तेषाम् अद्यैव मरणं भवतु अथवा युगान्तरे वा मरणं भवतु, तद्विषयेपि ते चिन्तिताः न भवन्ति। कदापि ते न्यायात् मार्गात् एकं पदमपि न विचलन्ति। धीराणां वैशिष्ट्यम् एतत्। इस सुभाषित में धीरों का स्वभाव का वर्णन है। दूसरे लोग उनकी निंदा करें या स्तुति करें, संपत्ति आए या जाए, आज ही मृत्यु हो या युगांतर में हो, वे न्याय मार्ग से थोड़ा भी विचलित नहीं होते। अहम् इदानीम् एकां कथां कथयामि। पुरातनकाले स्वामी सच्चिदानन्दः इति कश्चन साधुः आसीत्। सः तीर्थयात्रां कुर्वन् कदाचित् काशीनगरं गतवान्। तस्मिन् समये काशीनगरे योगानन्दमहाराजः इति अन्यः साधुः आसीत्। योगानन्दमहाराजः सच्चिदानन्दस्वामिनः कीर्तिं श्रुतवान् आसीत्। अतः सः तं स्वागतीकृतवान्, स्वस्य आश्रमं नीतवान्। योगानन्दमहाराजस्य आश्रमे सर्वदा प्रवचनादिकं प्रचलति स्म। सः तस्मिन् दिने प्रवचनं करणीयम् इति सच्चिदानन्दस्वामिनं प्रार्थितवान्। सच्चिदानन्दस्वामी अपि सन्तोषेण तत् अङ्गीकृतवान्। सर्वत्र सा वार्ता प्रसारिता अभवत्। तस्मिन् दिने सायङ्काले प्रवचनं श्रोतुं बहवः जनाः तत्र सम्मिलिताः अभवन्। न केवलं तावत्, काशीनरेशः नटवरसिंहः अपि वेषपरिवर्तनं कृत्वा प्रवचनं श्रोतुं तत्र उपस्थितः अभवत्। प्रवचनं प्रवृत्तम्, अत्यन्तम् उत्तमं प्रवचनम् आसीत्। सच्चिदानन्दस्वामिनः वाक्चातुर्येण सर्वेपि व्यामुग्धाः अभवन्। काशीनरेशः नटवरसिंहः अपि अत्यन्तं सन्तुष्टः अभवत्। सः प्रवचनानन्तरं सच्चिदानन्दस्वामिना मिलित्वा स्वीयं परिचयम् उक्तवान्। अनन्तरं भवान् कृपया मम राजभवनम् आगच्छतु इति तं निमन्त्रितवान्। सच्चिदानन्दस्वामी अपि सन्तोषेण महाराजेन सह राजभवनं गतवान्। स्वामिनः आगमनेन राजभवने सर्वेपि सन्तुष्टाः अभवन्। महाराजः अपि अत्यन्तं सन्तोषेण राजभवने सर्वत्र तं नीतवान्, सर्वं प्रदर्शितवान् च। स्वकीयं वैभवं प्रदर्शनीयम् इति तस्य इच्छा आसीत्। अतः सः तं प्रतिप्रकोष्ठं नीत्वा वैभवं सर्वमपि दर्शितवान्। अन्ते च तं स्वीयं कोशागारं नीतवान्। महाराजस्य कोशागारे धनकनकादिकं तु पर्याप्तमात्रेण आसीदेव, अन्यत्र अमूल्यरत्नानां सङ्ग्रहः आसीत्। महाराजः तं रत्नसङ्ग्रहं दर्शयन् अभिमानेन उक्तवान्, स्वामिन्, मम समीपे एतादृशः महान् सङ्ग्रहः अस्ति इति। तदा सच्चिदानन्दस्वामी उक्तवान्, महाराज, महान् सङ्ग्रहः अस्ति इति तु सत्यमेव, परन्तु एतेन किं प्रयोजनं? भवान् एतेषां सङ्ग्रहं कृत्वा किं साधयति? एतदहं न अवगच्छामि, कृपया विवरणं करोतु इति उक्तवान्। तदा महाराजः उक्तवान्, किं भवान् एवं वदति? एतानि सामान्यरत्नानि न, अत्यमूल्यानि रत्नानि। एतेषां रक्षणार्थमेव मया सहस्राधिकाः रक्षकाः नियोजिताः सन्ति, तदर्थं ते बहु वेतनमपि प्राप्नुवन्ति इति। तद् श्रुत्वा हसन् सच्चिदानन्दस्वामी उक्तवान्, महाराज, एतानि रत्नानि अमूल्यानि स्युः नाम, परन्तु एतेषां सङ्ग्रहणेन किमपि प्रयोजनं नास्ति। प्रयोजनरहितानि एतानि रत्नानि पाषाणसदृशानि एव, तेन किमपि प्रयोजनं नास्ति। अतः भवान् कृपया एतेषां विक्रयणं करोतु, प्राप्तेन धनेन राज्ये सर्वत्र विद्यालयानाम् आरम्भं करोतु, येन सामान्याः जनाः सर्वे शिक्षिताः भवन्ति, सुसंस्कृताः भवन्ति, तेन भवतः कीर्तिः वर्धिता भवति इति। मुनेः वचनं श्रुतवतः महाराजस्य। ज्ञानोदयः जातः। सः अनन्तरदिने एव तानि सर्वाणि रत्नानि विक्रीतवान्। प्राप्तेन धनेन नानाविधानि जनहितकार्याणि अनुष्ठितवान्। विशेषतया सर्वेषु नगरेषु ग्रामेषु च विद्यालयानाम् आरम्भं कृतवान्। तेन बहु शीघ्रं बहवः जनाः शिक्षिताः अभवन्, सुसंस्कृताश्च अभवन्। तेन कारणेन महाराज नटवरसिंहस्य ख्यातिः अपि दिगन्तविश्रान्ता अभवत्। कथायाः अर्थं ज्ञातवन्तः किम्? धन्यवादः। नमो नमः। इसी के साथ अब यह पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक के लिए धन्यवाद।